श्रीरङ्गनाथ पादुकासहस्रं पद्धति 28 सुभाषितपद्धतिः अनुष्टुप् कलासु काष्ठामादिष्टन् भूम्ने सम्बन्धिनामपि पादुका रङ्गधुर्यस्य भरताराध्यतां गदा। वसन्ततिलक सन्तस्वदेशपरदेशविभागशून्यं हन्तस्ववृत्तिमनखां न परित्यजन्ति राज्ये वने च रघुपुङ्गवपादरक्षा नैजं जहौ न खलु कण्टकशोधनं तद् ब्रह्मास्त्रतामधिजगामतृणं प्रयुक्तं पृथ्वीं शशासपरिमुक्तपदं पदत्रं किं वा न किं भवति केलिविधौ विभूनां पुण्यं शरव्यमभवत्पयसां निधिर्वा अन्येषु सत्स्वपि नरेन्द्रसुतेषु दैवाद्भ्रष्टः पदादधिकरोति पदं पदार्हः प्रायो निदर्शयति तत्प्रथमो रघूणां तत्पादयोः प्रतिनिधि मणिपादुके वा। मालिनी चरणमनखवृद्धे कस्यचित्प्राप्य नित्यं सकलभुवनगुप्त्यै सत्पथे वर्तते यः नरपतिबहुमानं पादके वाधिगच्छन् स भवति समयेषु प्रेक्षितज्ञैरुपास्यः। मन्दाक्रान्ता रामे राज्यं पितुरभिमदं सम्मदं च प्रजानां मादावव्रे तदहि भरते सत्यवादी ददौ च चिन्तातीतः समजनितदा पादुकाग्र्याभिषेको दुर्विज्ञानस्वहृदयमहो दैवमत्र प्रमाणम् नादिक्रामे चरणवहनात् पादुका पादपीठं यद्वासन्नं परमिह सदा भादिराजासनस्य पूर्वत्रैव प्रणिहितमभूद्धन्तरामेण राज्यं शङ्गे भर्तुर्बहुमतिपदं विक्रमे साहचर्यम् अपरवक्त्रा प्रतिपदचपलापि पादुका रघुपदिना स्वपदे निवेशिता समजनि निभृतस्थितिस्तदा भवति गुणश्रियमभ्युपेयुषां। वियोगिनी गतिहेतुरभूत् क्वचित्पदे स्थितिहेतुर्मणिपादुका क्वचित् न हि वस्तुषु शक्तिनिश्चयो नियति केवलमीश्वरेच्छया। गीति अधरीकृतोऽपि महदा तमेव सेवेद सादरं भूष्णुः अलभदसमये रामात् पादाक्रान्तापि पादुका राज्यम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथ पादुकासहस्रे सुभाषितपद्धतिरष्टाविंशी। ओम्।